भविष्यपुराणम् उत्तरपर्व त्रयधिकद्विशततमोऽध्यायः। रौप्याचलदानविधिवर्णनम्। श्रीकृष्णोवाच अतः परं प्रवक्ष्यामि रौप्याचलमनुत्तमम् यत्प्रदानान्नरो याति सोमलोकं नरोत्तमा। सहस्रेण फलानां तु उत्तमो रजताचलः पञ्चभिर्मध्यमप्रोक्तस्तदर्धेनावरस्मृतः। अशक्तो विंशतिरूर्ध्वं कारयेद्भक्ति तत्सदा विष्कम्भपर्वतांस्तद्वत् तुरीयांशेन कल्पयेत्। पूर्ववद्राजतान् कुर्यान् मन्दरादीन् विधानतः कलधौतमयांस्तद्वल्लोकेशान् कारयेन् नृप। ब्रह्म विष्णो शिवादींश्च नितम्बोऽत्र हिरण्मयः राजतं स्यात् यदन्येषां सर्वं तदिह काञ्चनं। शेषं च पूर्ववत् कृत्वा होमजागरणादिकं दद्यात् तद्वत् प्रभाते तु गुरवे रौप्यपर्वतम्। विष्कम्भशैलान् ऋत्विग्भ्यः पूजयेच्च विभूषणैः इमं मन्त्रं पठन् दद्यात् दर्भपाणिर्विमत्सरः। पितॄणां वल्लभं यस्माच्चर्मदं शङ्करस्य च रजतं पाहि तस्मान्नो घोरात् संसारसागरात्। इत्थं निवेश्य यो दद्यात् रजताचलमुत्तमं गवामयूतदानस्य फलं प्राप्नोति मानवः। सोमलोके स गन्धर्व किन्नराप्सरसां गणैः पूज्यमानो वसेद् विद्वान् यावदा भूतसम्प्लवम्। राजेश राजतगिरिं कनकोपलाली चन्नं प्रसन्नसलिले सहितं सरोभिः। यच्छन्ति ये सुकृतिनो विरजो विशोकं गच्छन्ति ते गतमलान् नृप सोमलोकं। गच्छन्ति ते गतमलान् नृप सोमलोकम्। इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे रौप्याचलदानविधिवर्णनं नाम त्रयधिकद्विशततमोऽध्यायः।